कायामवस्थित स्वस्वरूपतत्त्व वायुर्मवा निश्वास इत्युक्तरीत्या श्वासेन सकल जगद द्वैत विकल्प लक्षणा हरून्मेष मुच्छासेन स तदुपरम लक्षण रात्रि निमेषं च अनुमन्दत्यादित्ये दितं भवति योगनिष्ठानां तु श्वासोच्छ्वासयो होरात्रानुसन्धानं क्रियानिष्ठानं तु हनिरात्रौ वारम्भणि यस्य कर्मणा श्वास उच्छ्वासे च प्रोक्तवान् आरम्भः एवम् अनद्वयम् अपि प्रतिपत्तव्यम् इति अपि शब्दो अयनद्वयम् उच्छ्वासः भवति एकम् अयनम् और श्वासः भवति अपरम् अयनम् एवम् अयनद्वयम् अपि प्रतिपत्तव्यम् अपि शब्दो अग्निउदय समुच्चयार्थः। श्वास इति सर्वेषां प्राणिनां सामान्यतया चलति एव। हंस हंस इति मंत्रोऽयं जीवो जपति सर्वदा मोहाद् यो वै न जानाति पश्य मुक्तिः न सिद्ध्यति। यः एनं गुरुवक्त्राप् जानाति हकार सकार यो गमागम हकारेण बहिर्याति सकारेणाविषेत् पुनः हंस हंस इति मंत्रोऽयं जीवो जपति। यह बुद्धिपूर्वकं योगनिष्ठानां श्वास उच्छ्वासयोः अहोरात्रम् अनुसन्धानं क्रियानिष्ठानां तु ये योगनिष्ठाः तेषाम् अहोरात्रम् अस्य अनुष्ठानं क्रियते। षड्शताधिक एकविंशतिसहस्र एषु श्वासोच्छ्वासेषु तत्र किं कल्प्यते गणपतिः वाणीहिरण्यगर्भः लक्ष्मीनारायणः और उमा महेश्वरः जीवात्मा प्राणशक्ति परमात्मा इच्छाशक्ति परब्रह्म मोक्ष शक्ति इत्येतेषु किंचित किंचित ये अष्ट षड्सहस्र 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 एकसहस्र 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 इति क्रमेण अहोरात्रे तद्भवति योगनिष्ठानं। क्रियानिष्ठानां तु अहनिरात्रो वा आरम्भणीयस्य कर्मणः श्वासोच्छ्वासे च प्रवर्तमान आरम्भः। यदानीं कर्मानुष्ठानं भवति क्रियानिष्ठानम् एतावता अहर्निशं योगनिष्ठानम् और केवलं अहनि रात्रो वा आरम्भणीयस्य कर्मणः श्वासोच्छ्वासे प्रवर्तमान आरम्भः। यदानीं कर्मारम्भः भवति तदानीमेव अन्यथा अपि कर्मारम्भे किं किं क्रियते कर्मकाण्डं कः करोति यजमानः साक्षात् पुष्पहस्तः प्राणानायम्य आचम्य प्राणानायम्य यजमानः साक्षात् पुष्पहस्तः संकल्पं कुर्यात् ब्राह्मणाः स्वस्ति वाचयेयुः। एवं कर्मकाण्ड पद्धतिषु वर्तते। प्रति कर्मानुष्ठानस्य आरम्भे नित्यनैमित्तिक संध्यावन्दन इत्यादीनां प्राणायामः विद्यते। तत्र श्वासोच्छ्वासयोः अनुसन्धानं क्रियते कर्मिभिः कर्मनिष्ठैः। योगनिष्ठैस्तु अहर्निशम् एव क्रियते प्रतिदिनम्। एवम् अयनद्वयम् अपि प्रतिपत्तव्यम् अपि शब्दो अन्य उदय समुच्चयार्थः। अत्र समीरणोऽपि समुदयति इत्यन्वयः। अग्निरिह चिदग्निः तस्य त्वस्तवयो द्वादशान्त अवबोधव्यम्। अग्निपदेन चिदग्निः चित् च अग्निश्च चिदग्निः चिदग्निः एव तस्य अस्तमयो द्वादशान्त अस्तं द्वादशान्ते अस्तं हृदये मतान्तरे नाभिपदमे उदयः भवति। बाह्योदय समुच्चयार्थो वा तत्र मूलाधारेऽपि इत्यन्वयः पठ्यते। मूलाधारे समुदेतीति ततो यथा योगम ईडा पिंगलाभ्यं गच्छन् नासिका विवरेण अग्रतो बहिर्द्वादशाङ्गुलपरिमितो देशेस्तमेति पुनस्तत्रोद इति ताभ्याम् एवा गच्छन् मूलाधारे अस्तमेतीति तात्पर्यार्थः इनः सूर्यः इतर रूपेणेतरेतर
तरद इति इन्दुरूपेण अधोपानवृत्ति रात्रि इत्यर्थः। सूर्यस्य मूलाधार उदयो बहिः द्विषडङ्गुलेस्तमयः सोमस्य तु विपरीत इति भावः। चिदग्न्युदयपक्षे षोडशान्ते अमृतसोमोदयो मूलाधारे अस्तमय इति ज्ञेयं। मूले वामदक्षिणनाडिभ्याम् इत्यपरपूर्वपक्ष पक्षयोरप्युपलक्षणं द्रष्टव्यम्। चेतना धातुः चेतना धातुरीति विरोधार्थ अनेति अत्र बहुधा विदुः अपीत्यन्वयः। यद्यपि स तथा तथा वेद तथापि तदनुपपन्नम् इति तदभिप्रायः। तदाह न हीति यश्चेतना धातोरपीति वा अन्वयो अभिप्रेतः। रेतः शोणितजमिति ताम्बूल पूगचूर्णानां योग योगद्रावा इवे एव इति भावः। तद्वारेणेति मातुरभ्यां वहार्य मन्मत्र मनो प्राप्तस्तदभ्यवहारेण तदनुदर्गता। प्राप्य मातुः अभ्यवहार्य मंत्रम् अनुप्राप्य तदभ्यवहारेण तदुदरगतः सन् तत्पाकजरसाविष्टः काचित् नाडी। ये काचित् नाडी पुरा एकवारमपि आगता। सा नाडी अत्र मन्ये प्रायशः विश्वोदरा एव तत्र तन्त्रान्तरेषु योगशास्त्रेषु पाकजरसाविष्टः काचित् नाडी बहिर्वक्त्रे इति उक्तरीत्या तदरसेन सह तद्देहमात्रम् आविशति इति भावः। तो सा नाडी मन्ये विश्वोदरा इव अत्र अभिप्रेता। अलम्बुषा कुहु विश्वोदरा वारणा हस्तिजिह्वा एवं क्रमः भवति। श्रीचक्रे नाडीनां चतुर्दश नाडीनां भवति बहिर्चतुर्दशारे समावेशः और बहिर्दशारे भवति 10 वायूनां प्राणपान व्यान इत्यादीनां। और येषां प्राण और अपान मुख्यत्वेन ये अग्नेः रेचक पाचक शोषक आप्लावक उद्गारक इत्यादि 10 जठराग्नि कलानां भवति अंतरदशारे समावेशः। तो एवं यः न जानाति स योगी नामतः भवेत्। विहारो अभ्यंजन स्नानासनादि श्रद्धा अपत्य वांछा। आदिशब्देन अभिमताकार पुत्र चिंतादिकं मुक्तम्। तद्विषये च यदि तदीय देहम् आविश्य तदेहमात्रम् आविशति इत्यर्थः। तदीय देहम् आविश्य किं लिखं भट्टजी किं लिखितं यसीय देहम् आविश्य तद्देहमात्रम् आविशति इत्यर्थः। परम धामनो व्याप्तम् इति। परम धाम पर्यन्तं ततो उदगादनं तव धाम शिरः परमं पुनरिह यद समेत्य न पतन्ति कृतान्तमुखि। परं धाम्नो व्याप्तम् इति प्राक्तन कर्मणः परदेवता तत्त्वे पूर्वतया अवस्थितस्य विपाकसमये तद् उचितदेह संभविनी मातृगर्भे तत् कर्मवशात् तत्कर्मफलोपभोक्तृतया अंशवच्छेद अवेश संभव इति भावः। व्याप्तम् इति तस्य व्याप्तत्वाद् यत्रोपभोग उचितस्तत्र तत्रांशवेशः स्यात् इति सूचितं। यद्वा व्याप्तिमात्रम् एतदिति तात्पर्यान्तरम् आह सर्वगस्येति निसर्गतः स्वगतानां मनोबुद्धीन्द्रियादिशक्तीनाम् अभिव्यक्तो तत्साक्षिणस्तदन्तन्निमित्तको अंशवच्छेदसम्भव इत्यर्थः। कश्चित् कर्मप्रकारज्ञ इत्यत्र दीपान्तरं यथेति दृष्टान्ते समस्तं दाष्टान्तिकं प्रतिबिम्बितमित्यम् अभिप्रायेणाह। दीपात् इति कश्चिदेवं ब्रूत इत्येवं शब्देन कृतस्थो मूलवाक्यार्थो गृह्यते। अत्र पितुरिति दीपस्थानीयमुक्तं तत्परं धामेति च
दीपान्तरस्थानीयं तदर्थम् आह तस्य पितुरात्मेति आत्मान्तरभूतः सद सन्निधिभावः सौजस्कमिति चापज्यस्थानीयं मारुतेन त्विति दीपयित्री स्थानीयमुक्तं तदा दीपस्य संक्रमसमुचितो यः संक्षोभस्तत्स्थानीयं देहात्मनेत्यादिनोक्तं शुक्लधातुत इति तु वर्तिस्थानीयम् इति विभागः शुक्लधातुत इति शुक्लधातु द्वारेण संक्रान्तम् इत्यर्थः देहात्मना सकृत् सम्बध्य मदनोद्रेक विलीनाद् इति संप्रयोग समये पितुरेव देहाभिमान जीवचैतन्येन संजद स्पष्टं न वर्तते स्वामीचरण संबध्य शुक्ल धातु विलयः उसमें श्लोके जी स्वामीचरण अत्र चतुर्नवति श्लोकः पितुरात्मा पिता एव दीपाद्दीप इति दृष्टान्तम् जी दृष्टान्तः यथा एकेन दीपेन अपरः दीपः तेन अपरः दीपः तेन अपरः दीपः एवं सर्वेपि दीपाः किं भवन्ति सर्वेपि दीपाः प्रज्वलितानि एवमेव प्रज्वाल्यन्ते एवमेव अत्र पितुः सकाशात् तत्र दीपान्तरस्थानीयं तदर्थमाह पितुरात्मा आत्मा अन्तर्भूतः सन् इति भावः ये अस्य कृते वेदारण्यके छान्दोग्ये वर्तते तदस्य पंचमं जन्म एकस्य प्रथमं जन्म द्वितीयं जन्म भवति पुत्ररूपेण पंचमं जन्म तदस्य पंचमं जन्म पंचमी आहुति भवति योषिदादिषु तत्र या आहुति गर्भाधानं क्रियते तस्य नाम पंचमी आहुति तो पंचम्याम आहुत्यां ये आत्मा पुत्ररूपेण जायते तदर्थमाह तस्य पितुरात्मा आत्मा अंतर्भूतः सन् इति भावः सौजस्कम् इति चाज्यस्थानीयं मरुतेन तु इति दीपयित्री स्थानीयम् उक्तम् तदा दीपस्य संक्रम ये दीपाद्दीप इति दृष्टान्तः अत्र व्याख्यायते शुक्लधातुता इति वर्तिस्थानीयम् इति विभागः शुक्लधातुता इति शुक्लधातुद्वारेण संक्रान्तम् इत्यर्थः देहात्मना सकृत
तत्रता म्यूट् वर्तते स्वामीचरण। No. गर्भगतस्य शिशोः शरीरं सशरीरत्वं शरीरत्वमेव केषाञ्चित् मते अभिप्रेतं। तो तत्सर्वं गुरुक्रमेणैव ज्ञायते। आचार्य ओम नमो हम पदार्थाय लोकानां सिद्धिहेदवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावासी। आनंदमयोध्यासात् इत्यस्य विचारः चलति स्म। आनंदमयस्य मुख्यत्वम् अमुख्यत्वं वा यहापि अमुख्यत्वमेव तावत् प्रतिपादितम्। ननु न तु तस्यैव एव इत्यादि वाक्यस्य पर्यायचतुष्टये अपि अर्थैकरूप्यलाभः इति कारणं स्यात् इति चेत् न चरमप्रवृत्तभङ्गीभङ्गमिया प्रथमप्रवृत्तभङ्गीभङ्गा योगात्। तस्मात् आनन्दमय एव सर्वकारणभूत आत्मा इति तस्मिन् आनन्दमये श्रुतस्य आत्मशब्दस्य जीवब्रह्मसाधारण्यात् संशयम् आह अत्र इति। अत्र आनंदमय विषये ननु आत्मशब्दः साधारणोऽपि अब्रह्मविदां ब्रह्मविदाप्नोति परम् इति ब्रह्मोपक्रमात् तद्विषयो भवति। न हि जीवशब्दस्य ब्रह्मशब्दार्हता अस्ति परिच्छिन्नत्वात् न वा तद्विदः प्राप्तिरस्ति। जीवमात्रं विज्ञाय ब्रह्मविदाप्नोति परं यद्वा ब्रह्मज्ञस्य तन्निष्ठस्य मोक्षोपदेशात् जीवनिष्ठस्य मोक्षोपदेशः न क्वापि कृतम्। तत्संस्थो अमृतत्वमेति ब्रह्मसंस्थस्य अमृतत्वमपि न क्वापि निरूपितं शास्त्रेषु। न च सत्यज्ञानमनन्तम् इति लक्षणं तत्र अन्वेति। तन्निष्ठस्य मोक्षोपदेशात् इति सूत्रे जीवत्वं निषिध्यते। सत्यज्ञानमनन्तम् इति लक्षणं तत्र न अन्वेति। उच्यते ब्रह्मणः तद्विदो जीवस्य च उपक्रमोऽस्ति तयोर् आत्मशब्देन कस्य परामर्शो युक्त इति अनवधारणात् संशयः। आत्मशब्देन कस्य परामर्शः उक्तः ब्रह्मज्ञस्य ब्रह्मज्ञानीजीवस्य ब्रह्मणः वा। अत्र सन्ति प्रक्रियासु अवच्छेदवाद प्रक्रियायां जीवस्य नानात्वं न विद्यते। तत्र जीवस्य ब्रह्मज्ञाने जातेऽपि जीवस्य नानात्वं परिच्छिन्नत्वं न विद्यते। द्वितीये तत्र किं भवति ये कः न्यायः वर्तते एकः राजपुत्र भिल्लराजपुत्रन्यायेन सकृद्ज्ञातेऽपि जीवे जीवभावः निवर्तते ब्रह्मभावश्च अवशिष्यते। बृहत्तैक्यरो तत्र आत्मशब्देन ब्रह्मविदे एव परामर्शो युक्तः विभक्त्यैकवचनात् ऐक्यरूप्यात् वरुणाय अश्वं नयत स देवतां स स्वं देवता स्वां देवताम् आर्च्छत इति अस्य विवेकः जातः। किञ्चित् अत्र
कथम अस्य संसार दुःखमग्नस्य जीवस्य आनन्दमयत्वाभिधानम् इति चेत् न अत्र आनन्दशब्देन परब्रह्म उच्यते आनन्दो ब्रह्म इति व्यजानात् इति श्रवणात् मयड शब्दस्य विकारार्थत्वात् तत्कार्यभूतो जीव एव आनन्दमय इत्युच्यते। तो जीवे यत् आनन्दमयत्वं तत्र ब्रह्मणः विकार्यत्वात् आनन्दमयस्य विकार्यत्वे विकारार्थत्वात् नित्यसम्पन्न शिवत्वस्य ब्रह्मणः आनन्दमयत्वाङ्गीकारे अन्नमय प्राणमय मनोमय विज्ञानमयमानाम् आनन्दमयमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजात्मा भूयासं स्वाहा इति महानारायण उपनिषदि शुद्धि प्रार्थना द्वारेण शुद्धि प्रार्थना द्वारेण व्यर्थः स्यात्। शुद्धि प्रार्थना एव व्यर्थस्य तत्र आनन्दमयमात्मा मे शुद्ध्यताम् आनन्दमय आत्मना यदि जीवत्वं ब्रह्म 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 एव आनन्दमय आत्मा इति निश्चये सति तत्र अस्य शोधनं किमर्थं क्रियते? तो अस्य वाक्यस्यैव वैयर्थ्यं स्यात्। अतोपि अयमानन्दमय आत्मा जीव एव न परमेश्वरः इति प्राप्ते ब्रूमः आनन्दमयो अयमात्मा परमेश्वर इति। कुतः अस्य आनन्दस्य निर्तिशयत्वेन अभ्यासात् आनन्दमयो अभ्यासात् इति सूत्रम् अस्य विच्छेदः भवति आनन्दमय एव आत्मा परमेश्वरः कुतः अभ्यासात् सैषानन्दस्य मीमांसा भवति इत्यारभ्य मानुष विशेषादि प्रजापतिपर्यन्तं सत्तदानन्दस्य उपरि शतगुणमतिशयम् अविधाय स एको ब्रह्मण आनन्दः द्विब्रह्मानन्दो निर्तिशय शिरस्कत्वेन अभ्यस्यते। तदैतत् निरतिशयानन्दभाजनत्वम् अस्य संसारिणो न संभवति। जीवः संसारी जीवस्य संसारित्वं कर्तृत्व भोक्तृत्व अणुत्व सुखित्व दुःखित्व संसारित्वं जीवस्य भवति। अतैव आनन्दमयत्वं जीवस्य न संभवति किन्तु परमेश्वरस्य एव। तदुक्तम् आनन्दमयस्य ईश्वरत्वे नित्यशुद्धस्य तस्य कथं विशुद्धि प्रार्थना? अविदानीं श्रुतिः आगता अन्नमय प्राणमयमात्मन अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमयम आत्मा में शुद्धताम ज्योतिरहम विरजात्मा भूयासं स्वाहा। तो यदि आनंदमय से परमेश्वर रूपत्वं तर्हि अस्य शुद्ध्यर्थं किमर्थं प्रार्थ्यते? अस्य शुद्ध्यर्थं प्रार्थना व्यर्थं तस्य तत् सुसंगतं नास्ति। तदेतन्निरतिशयानन्दभाजनत्वम् अस्य संसारिणो न संभवति। यदुक्तम् आनन्दमयस्य ईश्वरत्वे नित्यशुद्धस्य तस्य कथं विशुद्धि प्रार्थना इति तत्र इदम् उक्तम्। यथा प्रकृष्टप्रकाशस्य चन्द्रस्य तिरोधापक घनापगमयैव प्रसादः तथा तस्य नित्यशुद्धस्य तिरोधानमलापनयनमेव शुद्धिः। तत्र यदि तर्हि श्रुतिवैयर्थ्यं स्यात् प्रार्थना वैयर्थ्यं स्यात् तन्न भवति। यतो हि आत्मनः नित्यशुद्धस्य सति अपि धूल्यन्धन्यायेन कदाचित् आत्मनः आत्मनि अशुद्ध्यादि यः भ्रमः जायते यद्वा अशुद्धिसम्पर्कः आत्मनि जायते परमेश्वरे तस्य अपायः तस्य निराकरणम् अत्र प्रार्थ्यते। तत्र इदम् उत्तरं तिरोधानमलापनयनम् एव शुद्धिः। तस्मात् आनन्दमयः परमेश्वर एव ननु आनन्द एव ब्रह्म इत्युच्यते। तद्विकारः आनन्दमयः मयटो विकारार्थत्वात् आनन्दमयस्य ईश्वरत्वाभ्युपगमे ब्रह्मणो अन्य ईश्वरः इति प्राप्नोति। तत्रवादिना प्रत्याक्षिप्यते भवता आनन्दमयः परमेश्वर एव इति प्रतिपादितम्। आनन्दमयस्य आत्मा तत्र आनन्दमय परमेश्वर एव इति प्रतिपादितं।
और आनंद एव ब्रह्म इत्यपि शास्त्रे उक्तम्। आनंदम ब्रह्मणो विद्वान् न बिभेति कुतश्चन। अत्र आनंद अत्र ब्रह्मणः इत्यस्मिन् षष्ठी विभक्तिः औपचारिकी प्रतीयते। यतोहि ब्रह्म आनंद ब्रह्मणः आनंदम् एव आनंदरूपत्वात् ब्रह्मणः असद्रूपत्वव्यावर्तनाय और जडत्वव्यावर्तनाय और किंचितकत्व यदवा परिचिन्नत्व व्यावर्तनाय भवति सदादि सदादीनां स्वरूपलक्षणया ब्रह्मणः प्रतिपादनम्। तत्र आनंद इति युक्ते सति ब्रह्मणः आनन्दत्वम् आनन्दरूपत्वम् एव ब्रह्मणः वर्तते। तो बहुता उच्यते परमेश्वर एव आनन्दमयः, ब्रह्म च आनन्दमयः। तर्हि आनन्द परमेश्वर ब्रह्मणो कश्चित् भेदः आशङ्क्यते। कदाचित् एक एव परमेश्वरः आनन्द एव तद्विकारः आनन्दमयः मयटो विकारार्थत्वात् आनन्दमयस्य ईश्वरत्वाभ्युपगमे ब्रह्मणो अन्य ईश्वर इति प्राप्नोति। तथा सति तस्य विकाररूपत्वात् अनित्यत्वं च इत्याशङ्कायाम् आह। आनन्दस्य यद्वा ईश्वरस्य विकाररूपत्वं विकाररूपत्वात् अनित्यत्वं च इत्याशङ्क्याम् आह। ये विकारः भवति तत्त्वतो अन्यथा परिणामः। विकारः यथा दधिः दुग्धपरिणामः दधिः विकारः। कथं शर्ममहोदय? एवमेव आचार्य, पूर्वस्था प्राप्तिर्भवितुं नार्हति, तत्त्वतः अन्यथा प्रथारूपत्वात्। विकारः तथा सति तस्य विकाररूपत्वात् अनित्यत्वं। तो तत्र विकाररूपत्वात् विकारस्य यत् विकृतं तत्तत् जातं यत्तत् जातं तत्तत् नक्ष्यति। तो एवं अनया रीत्या विकाररूपत्वात् अनित्यत्वं च इत्याशङ्कायामाह। विकारशब्दात् न इति चेत् न प्राचुर्यात्। विकारशब्दात् तन्न भवति इति न वक्तव्यम् इति चेत् न प्राचुर्यात्। अत्र प्राचुर्ये अर्थेपि विकारशब्दः अन्नमयादीनाम् इत्यादि विकारप्रायपाठोऽपि पूर्वपक्षावलम्बनतया सौत्र शङ्काभिप्रायविषयत्वेन दर्शितः। प्राचुर्यादिति सौत्रहेतोः प्राचुर्यार्थत्वादि इत्यर्थम् अभिप्रेत्य साध्याहारं व्याचष्यति मयट् शब्दस्य इति। अत्र भृगु वायु उक्तानंद रूप विकार विकारता औचित्यं विकारार्थ मयट् प्राय पाठम चादिलंघ्य कुतः प्राचुर्यार्थम अवसीयते इत्याशंक्याः अन्नमय इति। अन्नमयादीनां यथा अन्नादिविकार रूपत्वं तथा आनंदमयः इति आनंदविकारः। यथा मृदुविकारो मृण्मयो घटादि एवं आनंदमयः इति आनंदविकारः। तस्य किञ्चित् शिवार्कमणिदीपिका परिशील्यते, अवलोकयामः। अन्नं ब्रह्मेति व्यजानात् इत्यादिना अन्नप्राणमनो विज्ञानेषु महाबुद्ध्यवतारक्रमे ब्रह्मबुद्ध्यवतारक्रमेण आनन्दे ब्रह्मबुद्धिः प्रतिष्ठापिता। न च तत्रापि आनंद शब्देन परम ब्रह्म उच्यते। आनंदो ब्रह्म इति श्रवणात्।
मयट शब्दस्य विकारार्थत्वात् तत्कार्यभूतो जीव एव आनंदमय इत्युच्यते। नित्य संपन्न शिवत्वस्य च यद्विजात पूर्वपक्षः अधीः भगवो ब्रह्मेति तद विजिज्ञासस्व तद ब्रह्मेति न च तत्रापि आनंदो जीव इति वक्तुं शक्यते। अस्य उपसदनवाक्यम् इति प्राचीनेषु साम्प्रदायिकेषु ग्रन्थेषु अधीः भगवो ब्रह्मेति अस्य नाम भवति उपसदनवाक्यम्। तत्र उपसदनविधिः अपि वर्तते आगमशास्त्रेषु साम्प्रदायिकेषु आगमशास्त्रेषु। तत्र शिष्यः उपायनपूर्णपात्रः उपायनपाणिः दधि शर्प सर्षप दूर्वादि मङ्गलद्रव्याणि आदाय आचार्यस्य समीपं गच्छति। आचार्यश्च तम् अधीः भगवो ब्रह्मेति। तत्र प्रगुरः वैवारुणिः पितरम् उपससार अधीः भगवो ब्रह्मेति। एवमेव शिष्यः आचार्यं उपसमेत्य उपसदनवाक्यम् उच्चारयेत अधीः भगवो ब्रह्मेति। अधीः भगवो ब्रह्मेति तद्विजिज्ञासस्व तद्ब्रह्मेति आनंदो ब्रह्मेति व्यजानात् इत्यादि मध्यान्तपरामर्शेन अन्नादिषु ब्रह्मबुद्ध्यवतारेण तस्य ब्रह्मत्वावधारणात्। तो अन्नमयादिषु अवतारणेन तस्य ब्रह्मत्वावधारणा तस्य आनंदमयस्य स्यादेतत् भृगुवल्याम् अन्नादिषु मयट प्रत्ययाभावात् आधिदैविक समष्टि शरीर प्राणमनोविज्ञानेषु ब्रह्मशरीरत्वेन प्रसिद्धेषु ब्रह्मबुद्ध्यवतारणम् अवतारक्रमेण आनंदे ब्रह्मबुद्धिः प्रतिष्ठापिता इति युक्तम् आनंदस्य ब्रह्मत्वम् अर्थात् अन्नमयादीनां ब्रह्मत्वं न भवति इति पूर्वपक्षः। उत्तरपक्षः इह तु मयट प्रत्ययश्रवणात् इह नाम आनंदमये मयट प्रत्ययश्रवणात् आदिदैविक शरीरादिकार्येषु आध्यात्मिकशरीरादिषु जीवशरीरत्वेन प्रसिद्धेषु जगत्कारणात्मबुद्ध्यवतारक्रमेण आनंदमयी तद्बुद्धि प्रतिष्ठापिता। अतो अयम् आनंदमयो जीव एव इति युक्तम् इति पूर्वपक्षः। त्रिपाठी जी सन्ति किं? शिवमणि त्रिपाठी जी प्रणम्यन्ते स्वामिचरणः। अस्मि स्वामिचरणः। इतः अग्रे किञ्चित् पठ्यतां केषाञ्चित् दुरोस्थलानां विचारः भविष्यति। जी। अतो अयं तत्र कोलाहलः आगच्छति इको इति नामधेयः आगच्छति। ततो अतोऽयम् आनन्दमयो जीव एव इति युक्तम्। अन्नमयादीनां भृगुवल्युक्तान् उक्त अन्नादिविकारत्ववद् आनन्दमयस्यापि तदुक्त आनन्दविकारस्य स्थानप्रमाणबलात् प्रतीतेः इति। तत्र आनन्दमयस्यैव जीवत्वं यत् भवता यत् प्रतिज्ञायते तत्र हेतुः किम्? अवतारयति प्रतिज्ञाबलात् नहीं अवतारक्रमेण आनंदमये तद्बुद्धि प्रतिष्ठापिता। तत्र स्थानप्रमाणबलात् प्रतीतेः स्थानप्रमाणबलात् प्रतीतेः तत्र स्थानप्रमाणबलं किं भवति? स्थानं प्रधानं न बलं प्रधानं। स्थाने स्थितः का पुरुषो विधीरः भवति न? जी स्वामी। लोके प्रसिद्धं स्थानं प्रधानं न बलं प्रधानं। तत्र स्थानप्रमाणबलात् प्रतीतेः स्थानप्रमाणबलात् आनन्दमयस्य आनन्दविकारस्य एव आनन्दमयम् अयम् आनन्दमयो जीव एव इति उक्तम्। तत्र हेतुः अन्नमयादीनां भृगुवल्युक्त अन्नादिविकारत्ववत् आनन्दमयस्यापि आनन्दमयस्यापि तदुक्त आनन्दविकारस्य
बलात् प्रतीतेः प्रतीतेः इति नैतत् नैतद्युक्तं यतो नानन्दमये मये किन्तु प्राचुर्यार्थः अग्रे सैसानन्दस्य मीमांसा इति आरभ्य प्रवृत्तया आनन्दमीमांसया यतो वाचा निवर्तन्ते इति श्लोकेन च निरतिशयत्वरूपतत्प्राचुर्याभिधानात् इह मयटः प्राचुर्यार्थत्व एव तत्प्राचुर्यं कीदृशम् इत्याकाङ्क्षोत्थानसम्भवेन तदभिधानस्य आकाङ्क्षिताभिधानत्वेन सङ्गतिलाभात् श्रुत्यन्तरनिरीक्षणसापेक्षस्थानप्रमाणलभ्यार्थग्रहणात् विशेषकैमर्थ्याकाङ्क्षापूरकार्थग्रहणस्य युक्ततरत्वात् कैमर्थ एवञ्च कैमर्थक्य आकांक्षा जी स्वामी कैमर्थक्याकांक्षा मेरे स्थान प्रमाण बलम यत आनंदमयस्य किं लिखितम् आनंदमयस्य कस्मिन् आनंदमयस्य जीवत्वे यत् स्थान प्रमाण बलं प्रोक्तं तत्र प्राकरणिक वचन विशेषम ऐक्य आकांक्षा पूरकार्थ ग्रहणस्य युक्ततरत्वात् इत्येव नहीं तदविधानस्य आकांक्षिताभिधानत्वेन मयटः प्राचुर्यार्थत्वं कथं तो तत्र प्राचुर्यार्थम् एव मयट् इति तु प्रतिज्ञा वर्तते तत्र प्राचुर्यार्थं कीदृशं तत्र प्राचुर्यम् अपि बहुविधं भवति न वा भवति स्वामी एकस्तु सम्पूर्णे अष्टाध्यायी रामसलाई महाभागाः सन्ति मयट् प्रत्ययः अत्र केवलं विकारार्थे प्राचुर्यार्थे वा गृहीतं किन्तु मयट् प्रत्ययस्य बहुविधा अर्थाः सन्ति जी मयट् प्रत्ययस्य एकस्तु मयटः बहुविधा अर्थाः सन्ति भवतु नाम इतः तदविधानस्य आकाङ्क्षिताविधानपरत्वेन सङ्गतिलाभात् श्रुत्यन्तरनिरीक्षणसापेक्षस्थानप्रमाणलभ्य तत्र स्थानप्रमाणलभ्य अर्थग्रहणात् प्राकरणिकवचनविशेषकैः कैमर्थक्य किमर्थम् इत्यस्य भावः कैमर्थक्य किमर्थस्य भावः कैमर्थक्याकाङ्क्षापूर्णार्थग्रहणस्य युक्ततरत्वात् एकस्तु अस्मिन्नेव प्रकरणे तत्र अस्मिन्नेव प्रकरणे यादृशो अर्थः कल्प्यते तस्य तदविधानस्य अविधानत्वेन सङ्गतिलाभात् एकः पक्षः और अपरः श्रुत्यन्तरनिरीक्षणसापेक्ष स्थानप्रमाणलभ्यार्थग्रहणात् विशेष कैमर्थ्याकाङ्क्षपूरकार्थग्रहणस्य युक्ततरत्वात् किमर्थं भवति तस्य मयट् प्रत्ययस्य तस्मिन्नर्थे मयट् प्रत्ययः इति या कैमर्थक्य आकाङ्क्षा भवति तस्य पूर्णं भवति याचितमण्डनन्यायेन याचितमण्डनन्यायः ज्ञायते न ज्ञायते स्वामिनः याचितमण्डनन्यायः भवति अन्यत्र अस्मात् आभरणं याचयित्वा जी आत्मना अलङ्करणं क्रियते तत्र याचितमण्डनं भवति जी ये पुरा इदानीं विवाहादिषु तत्र पितरौ ज्ञातिबान्धवश्च तत्र नवोढायै
यद्वा विवाहिता तत्र वधू इत्यस्य कृते आभरणानि प्रयच्छन्ति स्म, सुवर्णादि आभरण। इदानीं किं क्रियते, सुवर्णकारस्य गृहात् भाटके स्वीक्रियते। इदानीं विवाहादिसंस्कारः सम्पन्नं भवति, तदनन्तरं प्रतिदीयते। जी ईदृशम् उदाहरणं याचितमन्नन्याय। तो तेन न्यायेन, अनेन न्यायेन श्रुत्यन्तरेभ्यः अन्यापि श्रुतयः सन्ति, तेभ्यः कैमर्थक्य आकांक्षा पूर्वकार्थग्रहणस्य युक्ततरत्वात्। तो कैमर्थक्य आकांक्षायाः पूर्तिः मयट् कस्मिन् अर्थे भवति तत्सर्वम् अन्यत्रस्मात् श्रुतिम् उदाहृत्य तस्य पूर्तिः जायते। दुःखसागरनिमग्नेन तेन आनन्दकणिकायाः यद्येष आनन्द आत्मा न स्यात्, तैत्तिरीयोपनिषदि वर्तते। जी तत् अस्यापि आनन्द इति, आनन्द एष आनन्दः न स्यात्, कः प्राण्यात्, कः जीवेत, एवं ये अपि दुरसम्पादकत्वात्। जी पठ्यतां, पुनः सम्पूर्णं पठ्यताम्। जी दुःखसागरनिमग्नेन तेन आनन्दकणिकाया अपि दुःसम्पादप्रायेण शङ्कते कथम् अस्य इति। अत्र अत्र ग्रन्थस्य अयम् अभिप्रायः। आनन्दमयो ब्रह्मेति न युक्तं, ब्रह्मपुच्छं प्रतिष्ठेति ततो भेदेन ब्रह्मणः प्रदर्शनात्, न च तत्र ब्रह्मशब्दः आनन्दमयपर एव। अन्नमयादिषु तस्येदमेव शिरः अयं दक्षिणः पक्षः इत्यादिना तत्तद अवच्छिन्नेषु अवयवादिषु शिरः पच्छ पुच्छादिकल्पना प्रायपाठेन ब्रह्मानन्दमययोः अभेदप्रतीतेरिति वाच्यम्। मनोमये पक्षशरीरः पुच्छनां ऋक्सामयजु अर्थर्वाङ्गिरसां तद्भिन्नत्वेन तथा प्रायपाठाद् सिद्धेः। अन्नमयादीनां शिरः पक्षादिषु अवयवीभावादेः तस्येदम् इति व्यतिरेकनिर्देशनावलम्बनस्य सत्त्वादिहानन्दमयस्य ब्रह्मत्वे तदेव तस्य पुच्छम् इति व्यतिरेकनिर्देशस्य कथञ्चिदपि आलम्बनासम्भवात्। न च अत्र ब्रह्मसम्बन्धः प्रणमादिविषयः असन्नेव स भवति। असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद् वेद सन्तमेनं ततो विदुः इत्यन्तरश्लोके ब्रह्मणि सदसत्त्वज्ञानयोः इष्ट अनिष्टफलदर्शनेन तस्य परब्रह्मत्वावसायात् लोकप्रसिद्धेषु प्रणमादिषु सत्त्वज्ञानशङ्का अनवकाशात्। न च अयं श्लोक आनन्दमयविषयः अन्नमयादिपर्यायश्लोकानां पुच्छवद्विषयत्वदर्शनेन तत्प्राय पाठाद् अस्यापि पुच्छवद्विषयत्वावगमाद् इति वाच्यम्। ब्रह्मश्रुतिभ्यां पुच्छविषयत्वेन पुच्छविषयत्वेन अवधृतस्य श्लोकस्य प्रायपाठेन पुच्छवद्विषयत्वकल्पना योगात्। यतो वाचा निवर्तन्ते अप्राप्य मनसा सह इति मनोमयपर्यायश्लोकस्य पुच्छवद्विषयत्वाभावेन प्रायपाठा सिद्धेश्च। मनसा सहेति श्रवणात् तत्रापि यथा कथञ्चित् विषयत्वम् अस्ति इति चेत् यदि एतावता तव सन्तोषस्तर्हि जितम् अस्माभिः आनन्दमयो जीवस्तस्य पुच्छत्वेन कल्पितं परं ब्रह्म पुच्छविषयौ श्लोकस्थ ब्रह्मशब्दौ जी श्लोके आनन्दमयो ब्रह्मेति ब्रह्मश्रुतिभ्यां जी ये अप्राप्य मनसा सह आनंदं ब्रह्मणो विद्वान् न विभेति कुतश्चन। अस्मिन् मनसा सह तत्र यथा कथञ्चित् पुच्छवद् विषयत्वम् अस्ति इति चेत् एतावता च सन्तोषः तर्हि जितम् अस्म। यदि केवलं विषयत्वं विज्ञानं प्रतिष्ठा, ब्रह्मपुच्छं प्रतिष्ठा,
तत्र पुच्छपदेन किम् अभिप्रेतं तु पुच्छवत् विषयत्वम् इति चेत् यद्यद्दिर्पक्षी इत्यादीनां पुच्छं भवति तद्वत् प्रतिष्ठा इति कल्पितं चेत् तो पुच्छविषयो श्लोकः स्वब्रह्मशब्दौ। तो यदि भवतां मते पुच्छविषयत्वम् अस्ति इति चेत् तत् तव सन्तोष पुच्छत्वे एव ब्रह्मणः पुच्छत्वे तव सन्तोषः वादी यत्र काक्वा उपालभ्यते तव सन्तोषः तर्हि जितम् अस्माभिः आनन्दमयो जीवस्य पुच्छत्वेन जीवस्य पुच्छत्वेन अस्माभिः आनन्दमयः जीवः आनन्दमयस्य जीवत्वम् इति विषय अस्माकम् एव पक्षः समर्थितः परं ब्रह्म पुच्छविषयो श्लोकस्थ ब्रह्मशब्दौ ब्रह्मपुच्छं प्रतिष्ठा इत्यस्मिन् ये एकैकस्य भवति सम्पूर्णं श्रुति मनसि निधाय एव सम्पूर्णम् अनुवाकम् उपस्थितं स्यात् तर्हि एव अस्य अर्थः सम्यक् वदति। तत्र च इति पदं ब्रह्मसत्त्वासत्त्वज्ञानवद्भिः वद्धि विधिजीव ज्ञानवद् विविध जीव परामर्श। सत्त्वासत्त्वज्ञानं जी, ब्रह्म सत्वा सत्व ज्ञानवद् विविध जीव परामर्श। पुरा मन्त्र आगतः जी, असन्नेव असद्ब्रह्मेति चेद्वेद असन्नेव भवति असद्ब्रह्मेति वेद चेत् जी, सन्तमेनं ततो विदुः। तो सत्व असत्व ज्ञानवद्भिः वद्भिः सत्व असत्व ज्ञानवत् द्विविध जीव परामर्शः जातः। एकस्तु यः असत् जानाति ब्रह्मणः ब्रह्मणि असदाभावक आवरणेन यः जीवः आवृतः नास्ति ब्रह्म इति यः जानाति, अपरः अस्ति ब्रह्म इति मात्रं जानाति। द्वितीयः तो एकः भवति ज्ञानवद् जीवः, द्वितीयः भवति ब्रह्म असत्त्वज्ञानवत् असत्त्वज्ञानवान् द्वितीयः जीवः। तो द्विविध जीव परामर्शी सर्वसामञ्जस्येन किम् अस्मद्मतम् अनेन अस्माकम् अभिमतम् अस्माकमेव सिद्ध्यति। जी, परं ब्रह्म तद्विकारलेशस्य जीवस्य कथं पुच्छम् इति चेत् इदानीं भवति ब्रह्म मोदश्च ये अत्र किमपि मोदः आमोदः प्रमोदः पक्षद्वयं जी, ब्रह्मपुच्छं प्रतिष्ठा निरवयवत्वात् ब्रह्मणः पुच्छविषाणादिकल्पना कुतस्मात् यदि श्रुतेः अनात्मत्वं स्यात् तो कुतः ब्रह्मणि पुच्छादि अवयवित्वकल्पना इति चेत् यथा प्राणमय पृथ्वी पुच्छं तथा सन्तु सन्तुष्यतु भवान्। ये प्राण इहापि ऋषीणां शैली एव प्रमाण। यथा संसारस्य निरूपणे किं वर्तते अश्वत्थं प्राहुरव्ययम् अमूलमेतत् बहुरूपरूपितम् किं स्मर्यते भवता एकायनोऽसो द्विफलस्त्रिमूलः चतुरसो पञ्चविधश्च सप्तत्वकष्टपिटपी नवाक्षी दशच्छति द्विखगो आदिवृक्षः। तत्र वटवृक्षरूपेण इव संसारस्य निरूपणं जातम्। अत्र ऋषीणां तित्तिर्पक्षी इत्यस्य साम्यत्वेन ब्रह्म निरूपितम्। मण्डूक्योपनिषदि मण्डूकप्लुतिन्यायेन पृष्ठे अकारम् अकारात् उकारे उकारं मकारे मकार ओंकारे ओंकारात् यथा मण्डूकः किञ्चित् पृष्ठतः गत्वा पुनः उत्प्लवते एवमेव अकार उकारे उकार मकारे मकार ओंकारे ओंकारात् साक्षात् तुरीये मण्डूकः यथा उत्प्लवति मण्डूकस्य प्लुतिर्भवति एवमेव माण्डूक्योपनिषदि
मण्डूक्यरीत्या तत्त्वस्य निरूपणं ऋषीणां शैली भवति अनेन अतीव समीचीनम् उक्तं श्रीकण्ठाचार्येण ऋषीणां शैली अनभिज्ञानां तदानीमपि शास्त्रीय अवतारः न भवति तो अत्र निरवयवत्वात् ब्रह्मणः पुच्छम् इति कल्पना कुतस्मात् ब्रह्म तद्विकारलेशत्वजीवस्य कथं पुच्छत्वम् इति चेत् तथा प्राणमस्य यथा प्राणमयस्य यथा प्राणस्य पृथिवी पुच्छं प्रतिष्ठा जी तथैव सन्तुष्यतु भवान् अनेनैव निर्वाहः प्राणमय अन्नमय विज्ञानमयादीनां यथा पुच्छपरिकल्पना भवति तथैव यः अपि ब्रह्मपुच्छं प्रतिष्ठा इति प्रतिपादितम् जी पदार्थदृष्टिविधानं यदा कथञ्चित् प्रवर्तते ये भवतां घटिकायन्त्रे समयः कति जातः फलार्थदृष्टिविधानं में चला प्राप्त फलार्थ फलार्थ दृष्टि विधानं यथा कथंचित प्रवर्तते एतेन पर्यायस्थत्वात् भृगुवल्यानन्दवद् आनन्दमयो ब्रह्म इत्यनुमानं निरस्तम् तस्य स्वप्रकरण एव स्पष्टं ब्रह्मभेदप्रतीतौ अप्रयोजकस्य अप्रयोजकसामान्यतो दृष्ट अनुमान मात्र तस्य मात्रत्वात् ब्रह्मत्वात् सिद्धेः ब्रह्मत्वासिद्धि ब्रह्मत्वं न सिद्ध्यति अनुमानमात्रत्वात् जी यथा विराट सूत्र हिरण्यगर्भ रूप ब्रह्माहं भावात् पदेषु समष्टि शरीर प्राण मनो बुद्धिषु बुद्ध्यवतार अवतारण क्रमेणोपदिष्ट आनंदो ब्रह्म एवं व्यष्टिजीवाहं भावास्पदेषु व्यष्टिशरीरादिषु बुद्ध्यवतारण क्रमेणोपदिष्ट आनंदमयो जीव इति दृष्टान्तेनैव सिद्धेश्च अतएव व्यष्टिशरीरादीनां जीवधर्मत्वमपि तद तदह तद अहं भावविषयत्वरूपसम्बन्धविशेषकृतम् उपपद्यते एवं आनंदमयस्य जीवत्वे तदुपासनाफलं फलं प्रक्रांत ब्रह्म विद्या फलाद अन्यद् वक्तव्यं स्यादिति चेत् नायं नियमः भूमविद्यायां तरति शोकम् आत्मविद् इति प्रक्रांत आत्मविद्या फलात् अन्यानि फलानि नामादि अशान्तोपासनेषु उक्त्वा प्राणोपासने तद अनु नामादि आशान्तोपासनेषु उक्त्वा शान्तं तज्जलानुपासीत तज्जलान् शान्तोपासीत नामम् आरभ्य नाम किं किं भवति नाम वाक् प्राण अन्नम श्रद्धा एवं सर्वान्ते भवति शान्त प्राण उपासने तदनुक्ति दर्शनात् तत्र अनुक्तं फलम् उपासना अनुगुणं कल्प्यं चेत् तद्वत् यहापि तथैव अस्तु यत्तु आनन्दमये मयट् प्राचुर्यार्थ इति तन्न अन्नमयादिषु मयटो विकारार्थ प्रायपाठानुसारेण आनंदमय शब्दस्य जीवपरत्वनिश्चायक प्रमाणानुसारेण त अत्र मयटो विकारार्थत्वात् पाश्चात्यम् आनन्दमीमांसादिकं तु ब्रह्मविदाप्नोति परम् इत्युपक्रान्त ब्रह्मविद्याफलरूपम् उक्तानुभाव्य ब्रह्मानन्दोत्कर्षविषयं भविष्यति मौध्वनि आयाति संकीर्ण अतएव तत्र ब्रह्मानन्दस्य स एको ब्रह्मण आनन्दः श्रोत्रियस्य च कामहतस्य इति अकामहत श्रोत्रिय साधारण्यम् आनन्दं ब्रह्मणो विद्वान् इति मुक्तभोग्यत्वं च श्रूयते ननु आनन्दमीमांसादेः प्राप्य ब्रह्मानन्दोत्कर्ष विषयत्वे तदुपपादकतया जगत्सृष्टृत्व वर्णनस्यापि तद्विषयत्वं युक्तम् आनन्दोत्कर्षस्य ऐश्वर्योत्कर्ष प्रयुक्तौ औचित्यात्
ब्रह्मानन्दोत्कर्षवर्णने वर्णने प्रथमावधिभूतस्य मानुषानन्दस्य तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुषानन्द इत्यैश्वर्यविशेषप्रयुक्ततयो उपक्रमेणोत्तरोत्तरम् आनन्दोत्कर्षस्य अपि प्रयुक्तत्व अवसायाच्च। तत्र उपरि उपरि उत्तरोत्तरस्य शतशतगुणितम् आनन्दस्य उत्तरोत्तरं विधाय आनन्दोत्कर्षस्य अपि ऐश्वर्योत्कर्षम् आनन्दस्य आनन्दस्य उत्कर्षस्य मनुष्य आनन्दम् आरभ्य प्रजापति पर्यन्तानाम् आनन्दानाम् उत्तरोत्तरं शतगुणितम् उत्कर्षः भवति तस्य प्रयुक्तत्वात् तस्य प्रयुक्तत्व अवसायाच्च। अवसायात् तथ्यं ब्रह्मणः सृष्टृत्ववर्णनादपि उपासनाराधित तत्प्रसादलब्धसामर्थ्यस्य सृष्टृत्ववर्णने वर्णने ततोप्यधिकम् ऐश्वर्यं सिद्ध्यति यथा प्रतर्दनविद्यायां विशीर्षाणं त्वाष्ट्रमहनम् इत्यादिना ब्रह्मविद् इन्द्रस्य सामर्थ्यम् इति। प्रतर्दन विद्या कौशितकी ब्राह्मणे वर्तते। जी स्वामी, किं भवति अस्मिन् स्वामी? विशीर्षाणां तत्र प्रायशः प्राणोपासना परोऽयं ग्रन्थः। विशीर्षाणं त्वाष्ट्रं अहनत त्वाष्ट्रम् अत् किं वर्तते अहनम् जी शीर्षाणं त्वाष्ट्रम् अहत प्रतर्दन इन्द्रः प्राणाभिमानी जी विशीर्षाणां त्वाष्ट्रम् अहनम् त्वाष्ट्रः वृत्रासुरः आसीत् जी ओ अपत्यं पुमान् न त्वाष्ट्रः जी स्वामी शरणम्। अष्टायाः अपत्यं पुमान्। जी सामर्थ्यातिशय वर्णने तत्प्रदातुः ब्रह्मणः ततो अधिकम् ऐश्वर्यं सिद्ध्यति। तस्मात् निरतिशयानन्दरूप परब्रह्म विकारो जीवो जगत्कारणभूतः आनन्दमय इति। अत्र श्रोत्रियस्य च कामहतस्य च इति वचनात् इन्द्रं तत्र मानुषम् आनन्दम् आरभ्य प्रजापति आनन्दपर्यन्तां ब्रह्मण आनन्दपर्यन्तानां यदि श्रोत्रियस्य अकामहतस्य श्रोत्रियः तु तत्र अनेन किं भवति रीजनिङ्ग् यदि कृते सति एवं निष्पद्यते यत् श्रोत्रियाः भवन्ति येन ब्रह्मात्मैक्यं शास्त्राणां वेदानां परमं तात्पर्यम् इति निश्चितं यस्य दृढं निश्चयः स भवति श्रोत्रियः। अकामहतः भवति प्रणीत बृहदैषणात्रितयवान्। इन्नं मानुषम् आनन्दम् आरभ्य पर्यन्तानाम् आनन्दानां यत् उत्तरोत्तरम् उत्कृष्टत्वम् आनन्दस्य उत्कर्षः यद् वेदे प्रोक्तं तत्सर्वम् आहत्य श्रोत्रियस्य अकामहतस्य च अपि भवति। जी तो अनेन श्रोत्रियः नाम यस्य अभेदज्ञानम् उत्पन्नम् अद्वैतज्ञानम् उत्पन्नम्। अकामहतः नाम यः मानुषं मानं दृष्टवदानुश्राविके यद्वा मानुषम् आनन्दम् आरभ्य प्रजापतिपर्यन्तानाम् आनन्दे निर्विण्णः। जी नो यदि चकारेण एवं न स्वीक्रियते तो तर्हि बहुवैषम्यं भविष्यति। श्रोत्रियस्य कामहतस्यापि भवति और मानुषम् आनन्दम् अपि श्रोत्रियस्य कामस्य भवति ततोपि एकशतगुणितम् आनन्दं तच्च श्रोत्रियस्य कामहतस्य भवति ततोपि शतगुणितम् आनन्दं पुनः श्रोत्रियस्य कामहतस्य भवति। तो यद् श्रोत्रियस्य कामहतस्य सर्वेषां तत्तत् आनन्दं भवति यद्वा श्रोत्रियः अकामहतश्च आनन्दादिभ्यः परतरः। जी तत्र ब्रह्मानन्द इत्यादिषु अपि तत्र केवलं नामतः सत्यसङ्कल्पत्वादीनां तस्यापि आनन्दत्वेन तत्र केवलं तस्य औपचारिकम् एव भवति। वस्तुतः आनन्दं तत्र
यादृशम् आनन्द तत्र आनन्दस्य भोक्तृभोग्यविभागाभावात् तत्र भोक्तृभोग्यविभागः नास्ति। अत एव आनन्दं यद्भवति तद् वस्तुतः एभ्यः येषु आनन्देषु ये प्राचां तत्र आसीत् ब्रह्मलोकपर्यन्तेषु सुखेषु कागविष्ठावत् यदतीव तुच्छ बुद्धिमताम् एव भवति स्वात्माभेदेन अभ्युपगमः। तद्वत् श्रोत्रियस्य च अकामहतस्य इत्येव मुख्यम्, न तु मानुषादि आनन्दानां तारतम्यम्। तद्रुजातम् आनन्दे सातिशयत्वं किञ्चित्कत्वं कदाचित्कत्वम् अभूत् न वा? जी स्वामी। मानुष्यादि आनन्दे सातिशयत्वं भवति। गन्धर्वाणाम् आनन्दम् अपेक्ष्य मनुष्याणाम् आनन्दं न्यूनं। गन्धर्वान् तत्र आजान् देवान् कार्मदेवान् देवानामपि न्यूनातिरेकं वर्तते आनन्दे। केवलं श्रोत्रियस्य अकामहतस्य एव आनन्दम् आनन्दम्, अन्येषां तु केवलं तत् आभासमात्रं भवति। आनंदाभास। जी। एका उक्तिः वर्तते, अनुभूतिं विना मूढः वृथा ब्रह्मणि मोदते प्रतिबिम्बितशाखाग्रफलास्वादनमोदवत्। जी। यदा प्रतिबिम्बिते दर्पणे प्रतिबिम्बत आम्र रसाल पनस कोविदार इत्यादीनां प्रतिबिम्बम् अवलोक्य तस्य स्वादः लभ्यते केनचित् रहस्यात्मा भेदेन येन अनुभूतं तस्यैव ब्रह्मानन्दस्य स एव आनन्दी भवति। जी। ब्रह्मणस्ततो अधिकम् ऐश्वर्यं सिद्ध्यति। तत्र ब्रह्मण एव ब्रह्मणः ब्रह्मानन्दम् एव भवति श्रोत्रियस्य अकामस्य। यतो हि सर्वे पदाः स्थिपदे निमग्ना इति न्यायेन ब्रह्मानन्दे सर्वाणि मानुष्यादि आनन्दानां समावेशः जायते। बोलो। जी स्वामी। तस्मात् निर्तिशयम् आनन्दरूप परब्रह्म विकारो जीवो जगत्कारणभूतः आनंदमय इति युक्तम्। इति युक्तम्। पूर्वपक्षः। जी। ननु ज्ञानविकासरूपावस्था विशेषविशिष्टस्य जीवस्येव ज्ञानविकासरूपावस्थित अवस्थाविशेषविशिष्टस्य जीवस्य एव जगत्सृष्टिरूप अवस्थाविशेषविशिष्टस्य ब्रह्मणोऽपि ब्रह्मविकारत्वं सम्भवति इति चेत् सत्यं। तथापि अत्र मयटु भृगु ब्रह्मयुक्त आनंद विकारार्थत्वं सिद्धौ तस्यानन्दस्य आनंद आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्नपि संविशन्ति इति वाक्येन कारणावस्थो ब्रह्मरूपत्वावगमात्। अवगमात्। कारणावस्थ ब्रह्मणस्य तपसा चीयते ब्रह्म ततो अन्नम् अभिजायत इति श्रुत्यन्तरेण जगत्सृष्टिसङ्कल्प रूपावस्थ विशिष्टत्वावगमात् तस्यैव तद्विकारत्वं न न संभवति। सम्भवति। इदं इदं चिन्त्यते। चिन्त्यते। आनंद शब्दाद् विकारार्थे मयट् कुतो लभ्यते। विकारावयवयोः अर्थयोः तद्विधायकान् नित्यं वृद्धशरादिभ्यः इति सूत्रत इति चेत् न। अच्छा, ये विकार अवयवो विकार अवयवयोः अर्थयोः तद्विधायकात् नित्यं वृद्धशरादिभ्यः जी। इति सूत्रतः आनंद शब्दात् विकारो मयट अर्थे वर्तते इति लभ्यते इति चेत् न तत्र। अच्छा, चतुर्थे अध्याये आसीत्, इदानीं प्राप्तः। जी। मयड् वा एतयोः
एतयोर भाषायां भावायां भाषायाम् हाँ, इत्यस्यापि अनुवृत्ते भाषायाम् अभक्ष्याच्छादनयोरिति मयड् वा एतयो ये वा अत्र वैकल्पिकं वर्तते द्विवेदी महाभाग एतयोः मयट् विकार विकारे प्राचुर्यार्थे प्राचुर्यार्थयोर मयट् तत्र वैकल्पिकेन वा इति विकल्पः वर्तते ट्रान्स्लैः सन्ति किम् समाहिता गुरवः सन्ति तत्र अत्र क्वचित् व्यापृता भविष्यन्ति मयड् वा एतयोर् भाषायाम् अभक्ष्याच्छादनयोः अभक्ष्ये और आच्छादने अपि मयड् इति वर्तते पूर्वसूत्रात् मयडादीनामिव भाषायाम् इति अस्य अपि अनुवृत्तेः कुतस्तर्हि शरमयं बर्हिर्भवति य आच्छादनं दर्भमयं वासो भवति इत्यादि श्रुतिषु मयट् प्रत्ययः यस्य पर्णमयी जुहुः भवति नासौ न स पापं श्लोकं शृणोति पापं श्लोकं शृणोति इत्यादि श्रुतौ इव च द्यच्छन्दसि इति सूत्रान्तर्गतः तद्धि एव सूत्रं छन्दसि अप्राप्त छन्दस्य अप्राप्त मयडो विधानात् तो केवलं प्राचुर्यार्थ एव नहीं केवलं विकारार्थ एव नहीं मयटः अन्यत्रापि मयट् प्रत्ययः प्रयुज्यते अत्र किञ्चित् हरितालिका चिह्नं दत्वा हैलैट् कृत्वा जी स्वामिचरण स्थाप्यताम् यथा अग्रे श्वः अध्येष्यामः स्वविचारयिष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मो परमार्थावभासि शादी ते स्वामिपादा नारायण प्रणम्यन्ते स्वामिचरण